इन्द्र उवाच। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिं महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। महालक्ष्माष्टकस्तोत्रं यः पठेन् भक्तिं मानरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मी भवेन्नित्यं प्रसन्ना वरदा शुभा। इतीन्द्रकृतमहालक्ष्माष्टकस्तवं सम्पूर्णम्। ॐ देवोव्याच देवदेव महादेव त्रिकालज्ञं महेश्वरः करुणाकर देवेशा भक्तानुग्रहकारक अष्टोत्तरं शतं लक्ष्म्यां श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच। देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यश्रवणं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं दिव्यं गुह्यत परं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मदीनां वरान्तानां निधीनां नित्यदायकं समस्तदेवसंसेव्य अणिमात्यष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याञ्जवक्ष्यामि समाहितमना शृणु। अष्टोत्तरं शतस्याः सा महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरि अङ्गन्यासकरन्यासः स इत्यादिप्रकीर्तः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्तभ्यामभयप्रदां मणिगणैर्नानाविधभूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदाशक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिः प्रसीद मह्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मलयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं सदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीरोद्भसम्भवाम् अनुग्रहपदां बुद्धिमनगां हरिवल्लभाम् अशोकममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं। पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतपुष्करिणीं शान्तां शुक्लमाल्यां वरां श्रियं भास्करीं बिल्वनिलयां वरारोहं यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रैणसौम्यां शुभप्रदां रूपवैष्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गा महाकाली ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवनितां लोकैकद्वीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदये कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये त्रिकालं यों जपेद्विद्वान् षण्मासं विगतेन्द्रिय दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोति यत्ततः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरशतं येन श्रियामवाप्नोति कोटिजन्मदरिद्रतः। भृगुवारे शतं धीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले। दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियामवाप्नोति कोटिजन्मदरिद्रतः। भुक्त्वा तु विपुलान् भोगन्न स्यात् सायुजमाप्नुयात्। प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये पठंस्तु चिन्तयेत् देवीं सर्वाभरणभूषिताम्। इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।